गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् अग्निर्वशुचिर्भव आदित्यायव तेजो भव विष्णुरिव श्रीमान् भव ब्रह्मैव राजुर्भव आयुराजुर्भव धान्यम् धनम् पशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः चिरञ्जीव चिरञ्जीव सुखी भव शतमानम् भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति समस्तदेवता सम्पूर्ण अनुग्रह प्रसादेन शीघ्रमेव आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु अखण्डलक्ष्मी दिनदिनाभिवृद्धिरस्तु। ఊరిన విద్యలకెల్లా అద్దనయుండెడి పార్వతీ తనయ ఓయి గణాధిప రాజస్వామి